क्षम्यतां कृपया वति न साक्षात् परात्मा निगमैकवेद्या गोदण्डरमहाकुलदैवतं मे आराधितो राजवरेञ्जयज्ञे रङ्गेश्वरो राजं सम्भावयन् कौशिकमादरेण संसान्त्वयन् गौतमधर्मपत्नीं सम्मोहयामास च योऽपि देहं कोदण्डरावः कुलदैवतं मे कृत्वा धनुर्भङ्गमवाप्य सीता हित्वा रामस्य च गर्वमेवं गत्वा पुरीमास पितुर्हिते यः कोदण्डरामः कुलदैवतं मे मुद्रावहन्यः पृथ्वाग्रमीशः मुदा वनं प्राप्य वसन् सदारः मभवद्विधेयः कोदण्डरामः कुलदैवतं मे संहृत्य युद्धे करदूषणादीन् सीताञ्जनीता विपिने विचिन्वन् शकुन्तराजाय ददौपदं यः कोदण्डरामः कुलदैवतम् सङ्गम्य सुग्रीवमरुत्सुताभ्यां सम्प्रेष्य सीता सविदं सरूतं सम्प्राप्य चूडामणिमाशु इष्टा कोदण्डरामः कुलदैवतं मे विभीषणाय व्यभयं प्रदाय विरोधिनस्तस्य पदं विदाय विहाय साप्राप्य पुरं प्रवर्यः कोदण्डरामः कुलदैवतं मे प्रविश्य राज्ञो भवनं सभायः प्रकृष्टसिंहासनसन्निविष्टा पट्टाभिषिक्तो विरराजयो वै कोदण्डरामः कुलदैवतं मे मदन्वये मत्पितृभिर्मया च महर्षि तुल्यै मयितो महात्मा मद्वागतेयो मनिनो पुराडः कोदण्डरामः कुलदैवतम् कोदण्डरामदशकं प्रेमिकेन्द्रपकीर्तिकं षडयान्यपटे नित्यं सप्राप्नोति सुखं परम्।